उदयरविसहस्रदोतितं रूक्षवीक्षं प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रं सुरपतिरिपुवक्षश्चेतरक्षोतिताङ्कं प्रणतभयहरं तं नारसिंहं नमामि। प्रलयरविकरालकाररुक्चक्रवालं विरलयदुरुरोचिरोचिदाशान्तराल प्रतिभयतमकोपात्युत्कटोच्चाट्टहासिन् दह दह नरसिंहासस्य वीराहितं मे। सरसरबर पादपादभाराभिराव प्रचकितचलसप्तद्वन्द्वलोकस्तुतस्त्वं रिपुरुधिरनिषेकणैव शोणाकृशालिन् दह दह नरसिंहासह्यवीर्याहितं मे। तव घनघनघोषो घोरमाघ्राय जङ्घा परिखमलघु मूरुव्याजतेजो गिरिश्च घनविकटतमागाद्वैतजङ्गालसङ्घो दह दह नरसिंहासह्यवीर्याहितं मे। कडकि कडकराजद्धाटकाग्रस्थालाभा प्रकटपटतडिते सत्कडिस्तादिभट्भिः कडुगकडुगदुष्टाटोऽप्यदृष्टिप्रमुष्टौ दह दह नरसिंहासह्यवीर्याहितं मे। प्रखरनखरवज्रोद्घातरोक्षारिवक्षः शिखरि शिखररक्तराक्त्यसन्दोहदेह सुवलि बशुभकूक्षे भद्रगम्भीरनाभे दह दह नरसिंहासह्यवीर्याहितं मे। स्फुरयति तव साक्षात्सैव नक्षत्रमाला शबिददिजिजवच्छोभाप्तनक्षत्रमार्गम् अरिधरधरजानासक्तहस्तयादो दह दह नरसिंहासह्यवीर्याहितं मे। कडुविकटसडौ गोद्घट्टनाद्रष्टभ्रूष्टयो घनपटलविशालाकाशलब्धावकाशं करपरिकविमर्दप्रोद्यमं ध्यायतस्ते दह दह नरसिंहासह्यवीर्याहितं मे। हठलुडधलखिष्टोत्कण्ठदोष्टविद्युत् षटषटकठिनोरपीडबिल्सुष्ठुनिष्ठां पठति नु तव कष्टादिष्टघोरान्ध्रमाला दह दह नरसिंहासह्यवीर्याहितं मे। हृदबहुमिहिराभाससह्यसंसाररंहो हुदबह बहुहेदि हे प्रियानन्दहेदि अहितविहितमोहं संवहन् सिंहस्य दह दह नरसिंहासह्यवीर्याहितं मे। गुरुगुरुगिरिराजत्कन्दरान्तर्गदेव दिनमणिमणिशृङ्गे वन्दवग्निप्रदीप्ते दददधिकडु दंष्ट्रप्रेभीषणोज्जिह्ववक्त्रे दह दह नरसिंहासह्यवीर्याहितं मे। विदधति कडाहोद्घट्टनेट्टाहहासं दह दह नरसिंहासह्यवीर्याहितं मे। त्रिभुवनतृणमात्रत्राणतृष्णन्तु नेत्रत्रयमधि लिखितार्चितिर्चविष्टपाविष्टपादं नवतररविताम्रं धारयन् रूक्षवीक्षं दह दह नरसिंहासह्यवीर्याहितं मे। भ्रमद बिभव भूभूतृभूरि भूभारसद्भिद् धनविभवविद भ्रूविभ्रमादभ्रशुभ्र जृजु भवभयथेर्भासि भो भो विभोभिर्दह दह नरसिंहासह्यवीर्याहितं मे। श्रवणखचितछन्दत्कुण्डलोच्छण्डखण्ड। भ्रुकुडिकडुललाटश्रेष्ठनासारुणोष्ठ वरदसुरदराजत्केसरोत्सारितारे दह दह नरसिंहासह्यवीर्याहिदं मे। प्रविकजगचराचन्द्ररत्नकोडीरशालिन् गलतल दुस्रो दाररत्नाङ्गदाढ्य कनककडककाञ्जीशिनीमुद्रिकावन् दह दह नरसिंहासह्यवीर्याहितं मे। अरिदरम सिखेटौ बाणचाभेखदांसन् मुसलमभिदधान पाशवश्याङ्कुशौ च करयुगलधित्रान्तसखिभिन्नारिभक्षो दह दह नरसिंहासह्यवीर्याहिदं मे। चड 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 दूरं मोहय भ्रामयारिन् खडि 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 कायं ज्वारय स्फोटय स्वा जहि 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 बेगं शात्रवंशानुबन्धं दह दह नरसिंहासह्यवीर्याहिदं मे। विधिभव विबुधेश भ्रामकान्तिस्फुलिङ्गप्रसविविकटदंष्ट्रप्रोजिह्वक्तत्रिनेत्र कलकलकलकामं पाहि मां ते सुभक्तं दह दह नरसिंहासह्यवीर्याहिदं मे। कुरु कुरु करुणां तासाङ्कुरां दैत्यपोदे दिश दिश विशदां मे शाश्वतीं देवदृष्टि। जय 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 मूर्ते नार्तजेदव्यपक्षं दह दह नरसिंहासह्यवीर्याहिदं मे। स्तुरितय महिदग्निसेविता नारसिंही तनुरिव परिशान्तामालिनी साभिदोलं तदखिल गुरुमाग्रशीतरूपालसद्भिः सुनियमनयकृत्यै सद्गुणैर्नित्ययुक्ता लिकुचति कलकसूनुसद्धितार्थानुसारि नरहरिनुतिमेतां शत्रुसंहारहेतुम् अखिलसकलपापध्वंसिनीयपडेतां व्रजति निहरिलोकं कामलोपात्यसक्तः।